अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकायां सप्तम स्कंदे हिरण्य सप्तम स्कंदे नवमोऽध्यायः प्रारंभः श्री नारद उवाच एवं सुरादयो सर्वे ब्रह्मरुद्रो पुरासरा न पयितुम् अशकत् मन्नु संग्रभम सुदुरासदम साक्षात् श्री प्रेषिता देवैर्दृष्ट्वा त्वं महदद्भुतम् अदृष्ट्वा अदृष्टा श्रुतो पूर्वत्वात् सा नोपयायो शंकिता सा नोपयायो शंकिता प्रह्लादं प्रसयमासो ब्रह्मावस्थितमन्तिके तातो प्रसमयो उपेहि स्वपित्रे कुपितं प्रभुं तथेति सनकैराजन् महाभागवतो अर्वकः उपेत्त भूवि कायेन ननाम विद्रितांजलि सपाद मूल पतितं तमर्भकं विलक्ष्य देवः कृपया परिप्लुतः उत्थाप्य तत्सृष्णिर् अदधात् कराम्बुजं कालाहिवित्रोस्तो धियां कृताभयं सतत् करस्पर्शो धूताखिलाशुभः सपदि अभिव्यक्त परात्मदर्शनः तत्पाद पद्मं हृदि निवृतो दधौ हृष्यत्पनु क्लिन्नो हृदस्रुलोचनं क्लिन्नो हृदस्रुलोचनं अस्तौषिद् हरिमेकाग्र मनसा सुसमाहितः प्रेम गदगदया वाचा तन्यास्तु हृदय क्षणः श्री प्रह्लाद वाचो प्रह्लाद वाचो श्री प्रह्लाद वाचो ब्रह्मादयो सुरगणामनयो अतोषिद्धः सत्त्वैकतानुगतयो वचसां प्रभाहि नाराधितुं पुरगुणैः पुरगुणैरधुनापि पिप्रु किं तुष्टुमर्हति स मे हरिरुग्रजाते मन्ये मन्ये धनाभिजनो रूपो तपः श्रुतौ यः तेयप्रभावबलपौरुषबुद्धियोगः नाराधनाय हि भवन्ति परस्वपुंसो भक्ता तुतोष भगवान् गजयूथपायो विप्राद्दिशरगुणयुतात् अरविन्दनाभोपदारविन्द विमुखात् सपचं वरिष्ठं मन्ये तदर्पितो मनो वचने हितार्थप्राणं पुनाति सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनादविदुषो करुणो विनीते जज्जज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्री तस्मादहं विगत विक्लवो ईश्वरस्य सर्वात्मना मही गृणामि अथा यथा मनीषं तस्मादहं विगत विक्लवो ईश्वरस्य सर्वात्मना मही गृणामि यथा मनीषं नीचो अजया गुणो विसर्गमनुप्रविष्टः पुयेत येन हि उमान् अनुवर्णितेन सर्वे हि अमी विधिकरास्तवो सत्त्वधाम्नो ब्रह्मादयो वयमेवेशो न चोद्दिजन्तः सर्वे हि ओमी विधिकरास्तवो सत्त्वधाम्नो ब्रह्मादयो वयमेवेशो न चोद्दिजन्तो क्षमायभूतायो उतात्मो सुखाय चास्य विकृतं भगवतु रुचिरावतारि तद्यच्छमन्नुमसूरश्चो हतस्तयाद्दो मोदति साधुरूपी वृश्चिकसर्पहत्या लोकाश्च निवृत्तिमितः प्रतियन्ति सर्वे रूपं नृसिंहो विभोयायो जनाः स्मरन्ति नाहं बिभेमि अजीतते अतिभयानकस्यो जिह्वार्कनेत्रभुकटीरवसो गृदंश्चात् अन्तःसजो खतजो केशरो शङ्कुकर्णात् निर्हादभीतो दिग्भादरी भिन्ननखाग्रात् त्रस्त अस्मि अहं कृपणवस्वलो दुःसहोग्रो संसारचक्रकदनाद् ग्रसतां प्रणीतः भद्यः सकर्मभिरसत्तम ते अङ्घ्रिमूलं प्रीतो अपवर्गशरणम् आह्वयसि कदा नु यस्माद् प्रिया प्रियवियोग संयोग जन्म शोकाग्निना सकलजनिषूदयमानः
दुःखौ सदम तदपि दुःखम् अतद्धिया अहम् भमो न भ्रमामि वदमि तव दासयोगम् स्वहम् प्रियस्य सुहृदः परदेवताया लीला कथास्तवो नृसिंह विरिञ्च गीतः अंजह स्थितर्मी अनुगृह्णनो गुणो विप्रमुक्तो दुर्गा निते युगो देपदो जुगलो जुगलयो हंस संज्ञः सोऽहं प्रियस्व सुहृदः परदेवताया लीला कथास्तवो नृसिंह विरिञ्च गीतः अंजह स्थितर्मी अनुगृह्णनो गुण विप्रमुक्तो दुर्गा निते पदो परो पदो जुगलालयो हंस संगः बालस्य नेह शरणं पितोरौ निसिंहो नार्तस्यो चागदं मुदन्वती मज्जतो नौ तप्तस्य तत्प्रतिविधिर्यो इहाञ्जश्रेष्ठोस्तावत् विभो तनुभृतां तदुपेक्षितानं जस्मिन् यतो जर्हि येन च जस्सो यस्माद् जस्मै यथा यदूतो यस्तु अपरो परो वा भावः करोति विकरोति पृथक् स्वभावः संचोदितहस्तदखिलं भवतः स्वरूपं माया मनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं जदजयार्पितस्वरोषारं संसारचक्रमजो को अतीतरेतोत्पदन्नः सत्वं हि नित्यो विजितात्मगुणः सधाम्ना कालो वशीकृतो विसृज्य विसर्गशक्तिः चक्रे विसृष्टम् अजयेश्वरो सरोषारे निष्पीड्यमानम् उपकर्ष विभो प्रपण्यं दृष्टा मया देवी विभो अखिलधिष्णाधिष्णपानाम् आयुः श्रियो विभवो इच्छति जानो जनो अयम् जे अस्मत्पितुः कपितो हासो विजृम्भितो भ्रू विस्फुर्जितेन लुलिता स तु ते निरस्तः तस्मादमुस्तनु भ्रीतां महमाशीषज्ञो तस्मादमुस्तनु भ्रीत्वां महमाशीषज्ञो आयुः श्रियं विभवमैन्द्रियो माभिरिञ्चात् नेच्छामि ते विलुलितानुरुविक्रमेण नेच्छामि ते विलुलिता अनुरुविक्रमेण कालात्मनो उपनयो मां निजभित्वपाशं कुत्राशी सहस्रुति सुखा मृगो तृष्णी रूपा केदम कलेवरम अशेषरूयां विरोह निर्विद्यते न तो जनो जाद अपीति विद्वान कामानलम मधुलवै समयं दुरापै काहं रजो प्रभव इशोतम अधिक अस्मिन् यातः सुरेतर कुले कौतवानुकंपा न ब्रह्मणो न तु भवस्यो न वै रमया जन्मे अर्पितः शिरसि पद्मकरः प्रसाद नैषा परावरमतीर्भवतो नो सात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरो रीवो ते प्रसादहो शिवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुज प्रपतनोपसंज्ञात् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनु या प्रपतनो प्रसंज्ञात् कृत्वात् पुषात् सुरोर्षीणा भगवान् गृहीत्वा सो अहं कथं नु विसृज्य तव भित्वसेवां मत्प्राणरक्षणम् अनन्तो पीतुर्वधश्च मन्येष्वभृत्वरीषि वाक्यमृतं विधातुं खरगं प्रगृज्य जवदचत् खर्गं प्रगृज्य जद् अवचाद् असद्विदित्सु स्वम् ईश्वरो मदपरो अवतु क्वं हरामि एकस्तमेव जगदेतत् अमुष्यो
यस्त्वम् आद्य अन्तयो पृथग कितगवश्यति मध्योश्च मध्योतश्च सृष्ट्वा गुण व्यतिकरम निजो मायेदम ननेव त्वयि रव रवसति रव रवसीतहस्तदनु प्रविष्टः एकस्तमेव जगत जगत एतस्तमेव जगत एतदमुष्यो जस्तमाद्य अन्तयो पृथग पृथगवश्यसि मध्यतश्च सृष्ट्वा गुण व्यतिकरम निजमाय एदम ननेव त्वयिरवसितः स्तनुः स्तदनुप्रविष्टः त्वयिरवसितः स्तदनुप्रविष्टः त्वं वा इदं जगद् जगद् सदीश त्वं वा इदं षद् षदसीद् षद् षदशी षदीश त्वं वा इदं षद् अषदीश त्वं वा इदं षद् अषदीश भवांस्ततो अन्यो माया जदात्मोपरबुद्धिर्यं हि अपार्थ यद्यस्सो जन्म निधनं स्थिति रिक्षणं च जद्वैवतो देव जद्वैवतो देव जद्वै जद्वैत तद्वैत देव त्वं वा इदं षद् असदीशो भवांस्ततो अन्यो माया जदात्मोपरबुद्धिर्यं हि अपार्थ यद्यस्सो जन्म निधनं स्थिति रिक्षणञ्च तद्वै तद्वैतो देव वसुकालवत् वसुकालवत् अस्त्रित्वर्वो वसुकालवत् अस्त्रित्वर्वो नश्येदम् आत्मनि जगत् विलयाम्बुमध्ये शेषे आत्मा शेष्यात् आत्मना निजसुखानुभवो निरीहो जस्येदम् आत्मनि जगाद् विलयाम्बुमध्ये शेष्यात्मना निजसुखानुभवो निरीह जगेन मिलितदृग् आत्मो निपीत निद्रस्तूर्ये स्थित न तु तमो न गुणांशो जुङ्क्षे तस्यैव ते बपूरिदं निजकालशक्त्या संचोदित प्रकृति धर्मेण आत्मगूढम् अम्भोषि अन्तःशयनाद् विरमत् समाधेर् नाभेर् नाभेर् अभूत् स कनिकाबटोवत् महाब्जम् तस्यैव ते बपूरिदं निजकालशक्त्या संचोदित प्रकृति धर्मेण आत्मगूढम् अम्बोषि अनंत शयनाद् विरमत् विरमत् समाधेर्नाभिरभूत् सकर्णिका बटवत् महाब्जम् तत्संभवो कोविरतो अन्यत् अपश्यमात्मनस्त्वं बीजमात्मनि ततः ततं स बहिर्विचिन्तो नाबिन्द्वादब्जो शतम् अप्सु नाबिन्द्वादब्जो नाविन्दद् अब्दो शतमप्सु निमज्जमानो जाते अङ्कुरे कथम् उहो मुपोलभेत बीजं स्वात्मो योनिरतिविस्मितो आश्रितो अव्यं कालेन तीव्रतपसा परिशुद्धभावः तमात्मीश भुवि गन्धमिवाति सूक्ष्मं भूतेन्द्रियाशयमयि विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरो करु करुरु करुरु नाशाश्वकर्णनयनाभरणायुधाढ्यं मायामयं सदुपोलक्षितो सन्निवेशं दृष्ट्वा महापुरुषाम् आपमोदं विरिञ्च तस्मै भवान् हयशिरःस्तनूवं तस्मै भवान् हयशिरःस्तनूवं हि बिभ्राद् वेदद्रुहौ अतिबलौ मधुकैटो भाक्षौ हत्वा नयच्छ्रुतिगणांश्च रजःस्तमश्च सत्यं तव प्रियमात्मनं तनु मामनन्ति इत्थं नेतिर्जगो ऋषिदेवशसावतारैर्लोकान् विभावयसि हंसि जगत्प्रतिपान् धर्मं महापुरुषपासि युगानुवृत्त्वं क्षण्यः कलौ जदभवः स्त्रियुग अथो शतं नैतद्मनोस्तवो कथासु विकुण्ठनाथो सम्प्रीयते दुरितदुष्टमसाद तीव्रं
कामातूरं हर्षशोक भयैशनार्दं तस्मिन् कथं तव गतिं भीमिष्यामि दीनः जिह्वै कतोच्युतो विकर्षति मा वितृप्ता शिष्णोन्नतःस्तक उदरं सवनं कुतश्चित् घ्राण अन्नतश्चपलदृक् च कर्मशक्तिर्भवो शपत्न इव गृहपतिं लुलन्ति एवं सकर्म पतितं भववैतरण्यां मन्य अन्न जन्म मरणासन भीत भीतम पश्यन जनम सपर विग्रह वैरमित्रम हन्तेतु हन्तेति परचर पिप्रिहि मूढमद्य कोनु अत्रो ते अखिल गुर भगवान प्रयास उत्वारणे अशो भव संभवो लोप हेतः मूढ़ेशु वै महदनुग्रहो आर्तबंधो किं तेन ते पियो जनानुसेवताम् न नैव द्विजे परो दुरत्तय वैतरण्यास्तद्भिर्जगायनो महामृतो मग्नचित्तः शेते ततो विमुखचेतस इन्द्रियार्थो माया सुखायो वरम उद्वहतो विमुडान प्रायेण देवमुनयो स विमुक्तिकामा मौनं चरन्ति विजने न परात्मनिष्ठा नैतान विहाय कृपनान विमुक्ष एक नान्यम तदस्य शरणं भ्रमतान पश्ये जन्म इथुनादि गृहमेधि सुखम हितुच्यम कंडूयनेन करयरीव दुक्ष दुक्षम तिप्पन्ति नेह कृपना बहु दुक्ष भाजम कंडूतिबत मनसीजम विषहेत धीरा मौन व्रत श्रुतो तपो अध्ययनम सधर्म व्याख्यारहो जपो समाधायो आत्मवर्गा प्रायः परम पुरुषो ते तु अजितेन्द्रियानं वार्ता भवन्ति उतो नो वात्रो तु दम्भिकानं रूपे इमे सदसती तवो वेद सृष्टि बीजाङ्कुरौ इवो न चान्यद् अरूपकस्य युक्तः समोक्षन्मुभयत्रो विचक्षति त्वां वेगेन वह्निमेव धर्षो नान्नतो शात् त्वं वायुरग्नि रवनीर वियद अम्बमात्रा प्राणेन्द्रियानि हृदयं चिदनुग्रहस्य सर्वं तमेव सगुणो विगुणश्च भुमन् नान्यं तदस्ति अपि मनोवचसा निरुक्तं नैते गुणान गुणिनो महदादयो ये सर्वे मनः प्रवितयोः सहदेव मर्ता आद्यन्तपन्त उरुगाय वेदं विदन्ति हि त्वम् एवं विमिश्रो सुदियो विरमन्ति शब्दात् तत्ते अर्हतमो नमस्तुति कर्म पूयः कर्म श्रीतिश्चरणयो श्रवणं कथायं संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनः परमहंसगतो लभेत श्रीनारद उवाच एतावद् वर्णितो गुण भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यतो मन्नोरभाषतो श्री भगवान वाचो प्रह्लाद भद्र भद्रं ते प्रीतो अहं ते असुरोत्तमं बलं वृणीष्वाभिमतं कामो पूरो अस्मि अहं निणां मां प्रणीतो आयुष्मान दर्शनो दुर्लभम हि मे दृष्ट्वा मां न पुनर्जन्तुर्नात्मनं तप्तुमर्हसि प्राणन्ति हि यथो मां धीरः सर्वभावेण साधवः श्रेयोस्कामा महाभाग सर्वासाम आशिषं पतिं सिनार्दवाचो एवं प्रलभ्यमान ओपि वरैर्लोको प्रलोभनै एकान्तित्वात् भगवती नैच्छत्तान असुरोत्तम इति श्रीमद्भागवत जी महाभारत भगवान संगीतायां भैया शिक्षां सप्तम स्कंदे प्रह्लादाननुचरिते नवमोऽध्यायः समाप्तः अथो श्रीमद्भागवत जी महाभारत भगवान संगीतायां भैया शिक्षां सप्तम स्कंदे दशमोऽध्याय प्रारंभः श्रीनारदुवाच भक्ति योगस्य तत्सर्वम् अन्तरायतयार्भकः मन्नवान ऋषि के संस्मयमान उवाच श्री प्रह्लाद उवाचो मां प्रलोभयत्पत्यासक्तं कामेषु त्वयिर्वरै तत्संग भीत निर्विन्नो मुमुक्षुस्तम उपाश्रितः भृत्तो लक्षोन जिज्ञासूर भक्त्यं कामेषु अचोदयत् भवान संसार बीजेषु हृदय गंतीषु प्रभु नान्यथा ते अखिल गुर घटेत करुणात्मनः जस्तु आशीष आश्यास्ते
न स भृत्यो स वै वणिको आशासनो न वै भृत्यो स्वामिन्यासीषु आत्मनः न स्वामी भृत्ततः साम्यं मिच्छन् जोराति चाशीषः अहं तु अकामस्त्वद्भक्तोस्त्वञ्च स्वामी अनपाश्रयो नान्ये नान्यथा हावयो अर्थो राजसेवकयो रिवो यदि दास्वसि मे कामान् वरांस्त्वं वरदर्शवो कामानं हृदि असंग्रहं भवतु भवतस्तु विनेवरम् इन्द्रियाणि मनः प्राणो आत्मा धर्म धृतिर्मति ह्री श्री तेयः श्रीतिः सत्यं यस्सु नश्यति जन्मना विमुञ्चति यदा कामान् मनवो मनसस्थितान् तर्हि एव पुण्डरीकाक्षभगवत्ताय कल्पते ॐ नमो भगवते तुभ्यां पुरुषाय महात्मने हरये अद्भुतसिंहाय ब्रह्मणे परमात्मने भगवान् वाचो नैकान्तीन मे मयि ज्वातिहासीशो हास आशासति अमत्रो च जे भवद्विदः तथापि मन्नन्तर मे तदत्रो दैत्येश्वराणां मनुभुंशो भोगानो कथामदीयाजुषमानो प्रियास्तमावेशो मामात्मने शन्तमेकं सर्वेषु भूतेषु अधियगमीशं जजस्व योगेन च कर्म हिन्नन् भगेन पुण्यं कुशलेन पापं कलेवरं कालजवेन हित्वा कीर्तिं विशुद्ध्यां सुरलोकगीतां वितायो ममेश्वसि मुक्तबन्धः ज एतत्कीर्तयेत् मह्यं तया गीतमिदं नरः त्वां च मां च स्मरणकाले कर्मबन्धात् प्रमुच्यति प्रह्लादवाचो वरं वरयो एतत्ते वरदेशात् महेश्वरात् यद् अनिन्दत् पिता मे त्वम् अविद्वांस्ते यहामैश्वरं विद्वामर्षाशयो साक्षात् सर्वलोकगुरुं प्रभुं भातृहेति मृषादृष्टिस्त्वद्भक्ते मयि चान चाघवान् तस्मात् पिता मे पूयेतो दुरन्तात् दुष्टरात् अघात् पुतहस्ते अपाङ्गो संदृष्टस्तदा कृपणवत्सल भगवान् वाचो त्रिसप्तभिः पिता पुतः पितृभिः सहोति अनग यत्साधु अस्य कुले यातु भवान् वैकुलपावनः यत्र यत्रो च मद्भक्त्या प्रशान्तः समदर्शिनः साधवः समुदाचारास्ते पूयन्ते ओपि कीकटः यत्र यत्रो च मद्भक्ता प्रशान्तः समदर्शिनः साधवो समुदाश्चारस्ते पूयन्ते ओपि कीकटः सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उच्चावचिषु दैत्येन्द्रो मद्भावो विगतस्पृह भवन्ति पुरुषो लोके मद्भक्तास्त्वम् अनुव्रतः भवान् मे खलु भक्त्यानं सर्वेषां प्रतिरूपधृ कुरु त्वं प्रेत्तो कृत्वानि पितुः पुतस्य सर्वोश मदङ्गस्पर्शनेन अङ्गो लोकानुयस्वति सुप्रजाः पित्रञ्च स्थानमत्तिष्ठो यथोक्तं ब्रह्मवादिभिः मय्याविश्यो मनःस्तात् कुरु कर्माणि मत्पर नारसिंहनारदवाचो प्रह्लादयोऽपि तथा चक्रे पितुर्यत्सम्परायिकं तथा हो भगवान् राजन् अभिषिक्तो दियातिभिः प्रसादोसुमुखं दृष्ट्वा ब्रह्मा नरहरिं स्तुत्वा वाग्भिः पवित्राभिः प्राहो देवादिभिर्वृतः ब्रह्म उवाच देवो देवाखिलाध्यक्ष भूतभावनपूर्वजो दृष्टा ते निहत पापो लोको संतापनो असूरो जो असौ लब्धवरो मत्तो न बद्धो मम सृष्टिभिः तपो योग बलोन्यद्धो समस्त निगमा अहनन दृष्टा तत्तनयो साधुर्महाभागवत अर्वकः तया विमोचितो मृत्योर्दृष्टा त्वं स्वामी अतो अधुना
दृष्टा तत्तनयो साधुर्महाभागवतो अर्वकः तया विमोचितो विमोचितो मृत्योर्दिष्टा त्वं समीतो अधुना एतद् वपुस्ते भगवान् धायतो परमात्मनः सर्वतो गप्ति संत्रासात् मृत्योरोपि जिघांसतः। श्री भगवान वाचो मैवं विभो असुरानान्ते प्रदियो पद्मसंभव बरह क्रूर निसर्गानां महीनाम अमृतम यथा। श्री प्रह्लाद श्री नारद वाचो इत्युक्त्वा भगवान राजन्स ततश्चान्तर्दधि हरिः अदृश्यः सर्वभूतानां पूजितः परमेष्ठिना ततः संपूज्य शिरसा भवन्दे परमेष्ठिनं भवं प्रजापतिनो देवानो प्रह्लादो भगवत्कलः। ततः काव्यादिभिः स्वार्धं मुनिभिः कमलाशनः दैत्यानां दानवानाञ्च प्रह्लादम् अकरत् पतिं प्रतिनन्दो ततो देवः प्रयुज्यो परमाशीषः सधामनि जजुराजन् ब्रह्माद्यः प्रतिपूजितः। एवं च पार्षदो विष्णुः पुत्रो त्वं प्रापितो दितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनश्च विप्रशापेन राक्षसौ तौ बभूवतुः कुम्भकर्णो दशग्रीवौ हतौ तौ राम हतौ तौ राम विक्रमै सयानौ युधि निर्भिन्नहृदयौ रामसायकै तच्चित्तौ जहतुर्देहं यथा प्राक्तं जन्मनि तौ विहा अथो पुनर्जातौ शिशुपालो करुषजौ हरौ वैरान् बन्धेन पश्यत हस्ते शमीयतु एनः पूर्वकृतं त्वत् एवं पूर्वकृतं यत् तद्रायणः कृष्णवैरिणः जहुस्ते अन्ते स्तदात्मनो कीटः पेशस्कृतो यथा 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 भगवतु भक्त्या परमया अभिधा नेपाश्चैद्दादयुः सात्मं हरेः स्तच्चिन्तया जजुः अक्षातं सर्वमेतं ते यत् मां त्वं परिपिष्टवान् दमो घोषसुतादीनं हरेः स्वात्ममपि दिशाम् एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्या वधू यत्रादित्वै आजत्रादिदैत्वयोः एषा ब्रह्मण्यो देवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्या वधू यत्रादिदैत्वयोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च यथार्थं चास्य वै हरेः। सर्गस्थित्यप्पयैशस्य सर्गस्थितिप्पयैशस्य गुणकर्मानुवर्णनं परावरेशं स्थानानां कलेन व्यत्ययो महान् धर्मो भागवतानाञ्च भगवान् येन गम्यते आख्याने अस्मिन् समं नातम् आध्यात्मिकम् अशेषतः ज एतत् पुण्यमाख्यानं विष्णोर्बीजोपबृंहितं एतत् पुण्यमाख्यानं विष्णोर्बीजोपबृंहितं ज एतत् पुण्यमाख्यानं विष्णोर्बीजोपबृंहितं कित्तयेच्छ्रद्धया श्रुत्या कर्मपाशैर्विमुच्यते। एतद् ज आदिपुरुषस्य मृगन्धलीलां दैत्येन्द्रो जूथपोवधं प्रयतो पठेत् दैत्वात्मजस्व च सतां प्रबलस्य पुण्यं श्रुत्यानुभावमकुतो भयमेति लोकं जूयं निलोके बत भूरिभागा लोकं पुनानामुनयो वियन्ति येषां गृहानुअवसितीति साक्षाद् गुणं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्ब्रह्मिज्ञो कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेयो आत्मार्हणीयो विधिकृत्गुरुश्च न यस्य साक्षाद्भवपद्मजादिभिः
रूपं धेया वस्तुतयोपवर्णितं मौनेन भक्तोपशमेन पूयिता प्रसीदताम एषो सत्वतां पति स एष भगवान् राजन् व्यातनोत् विहतं यशः पुरा रुद्रस्य देवस्य मयेन अनन्तमाहिना श्रीराजवाचो कस्मिन् कर्मणि देवस्य मयोहनं जगदीशितु यथा चोपोचिता कीर्तिः कृष्णेन अनेन कथ्यतां श्री नारद वाचो निर्जिता असुरा देवैर् युद्धो नेनोपो बृंहित्वै मयीनां परमाश्चर्यं मयं शरणं माजजु स निर्मायो पुरस्त्रिशो हैमी रोपायसीर्विभु दुर्लक्षापायो संयुगा दुर्वितर्कपरिच्छदः ताभिस्ते असुरसेनान्य लोकां स्त्री न सेश्वरात्निपो स्मरन्तो नाशयाञ्चक्रुः पूर्वो वैरमलक्षितः ततस्ते सेश्वरा लोका उपासाद्येश्वरं नतः त्राही नस्तावकान् देव विनष्टां स्त्रीपुरालयै तथा अनुगृह्य भगवान् माभीष्टेत सुरानो विभुः शरं धनुषि सन्धायो पुरेषु अस्त्रं व्यमुञ्चत ततो अग्निर्वर्णा ईशवो उत्पेतुः सूर्यमण्डलात् तथा मयूखो सन्दोहा नादृशन्तो पुरोयतु त्वयि स्पृष्टा व्यासवः सर्वे निपतु स्म पुरौकशः तान् अनीयो महायोगी मयोः कूपोरसे अक्षिपत् सिद्ध्यामृतोरसस्पृष्टा वज्रसारा महोयसः उत्तस्तुर्मेघदलना विद्युता इव वन्नयो विलक्ष्यो भग्नसङ्कल्पं विमनस्कं वृषोद्भजं तदायं भगवान् विष्णुस्तोत्रोपायम् अकल्पयत् वत्सश्चाशित् तदा ब्रह्मा स्वयं विष्णुरयं हि गौ प्रविश्य पूरं काले रसो कूपामृतं पपौ ते असुरा हि ओपि पश्यन्तो न नषेधन् विमोहिता त्वद्विज्ञाय महायोगी रसोपालानिदं जगौ स्वयं विशोकः शोकार्तानो स्मरन् दैवगतिञ्च तामा स्मयन् विशोकः शोकार्तानो स्मरन् दैवगतिञ्च तां देवो असुरो नरो अन्नो बाणेश्वरो अस्ति य कश्चन आत्मनो अन्यस्वादिष्टम् दैवेनापोहितुं दयो अथाशौ शक्तिभिः स्वाभिः शम्भुः प्रधानेकं व्यधात् अथाशौ शक्तिभिः स्वाभिः शम्भुः प्रधानेकं व्यधात् धर्मज्ञानो विरक्तिध्वतपो विद्याक्रियादिभिः अथाशौ शक्तिभिः स्वाभिः शम्भो प्रधानेकं व्यधात् धर्मज्ञानो विरक्तिद्धि तपो विद्याक्रियादिभिः रथं सुतं ध्वजं वाहनो धनुर्वर्म सरादीयत् सन्नद्धो रथमस्तायो शरं धनुरुपाददि शरं धनुषि सन्धायो मुहूर्तेरभिजितीश्वर ददाहुतेन दुर्भेद्या हरो अथा अरिपुरो निप दिवि दुन्दुभयो नेदुर्विमानसत्सङ्कुलः देवर्षि पितृसिद्धेशा जयति कुसुमोत्करै अर्ब अवाकिरन् जग्गुर्हृष्टा नृतुश्चाप्सरोगणः एवं दग्ध्या पुरस्त्रिशो भगवान् पुरुहा निपो
ब्रह्मादिभिः स्तूयमानः स्वयं स्वं स्वं धाम प्रत्युपद्यत एवं विधान्यस्यो हरेः समायया विडम्बमानसो लोको लोकम् आत्मनः बिरजानि गीतान् ऋषिभिर् जगद्गुरुर् लोकम् पुना पुनान् पुनान्यपरं पुनानन्यपरं वदामि किम् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकां सप्तम स्कंदे प्रह्लादचरितं पुरोव्ययश्चोदशमोऽध्यायः समाप्तः दशमोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकां सप्तम स्कंधे एकादश अध्यायः प्रारंभः श्री उवाच श्रुते हितं साधु सभासोभाजितं महत्तमाग्रम उरुक्रमात्मनः युधिष्ठिर दैत्यपतिर्मुदान्वितः प्रपच्छो भूयस्तनयम् स्वयंभुवः शिशुकुवाच श्रुते हितं साधु सभासभाजितं महत्तमाग्रन्न उरुक्रमात्मनः युधिष्ठिर दैत्यपतिर्मुदान्वितः प्रपच्छो भूयस्तनयम् स्वयंभुवः चिद्युधिष्ठिरुवाच भगवन् श्रोतुमिच्छामि नृणां धर्मसनातनं वर्णाश्रमाचारयुतं यत्पुमानो विन्दति परं भवानो प्रजापतिः साक्षात् आत्मजः परमेष्ठिना सुतानं सन्मतो ब्रह्मं स्तपोयोगसमाधिभिः नारायणो पराभिप्रा धर्मं गुह्यं परं विदुः करुणः साधवो सान्त्वस्त्वद्विधान तथा परिसिनाद्वाचो नत्वा भगवति अजायो लोकानं धर्मसेतवे वक्ष्ये सनातनं धर्मं नारायणो मुखच्छ्रुतं जो अवतीर्यात्मनो अंशेन दक्षायन्यात्मू धर्मतः जो अवतीर्यात्मनो अंशेन दक्षायन्यान्तु धर्मतः लोकानं सस्तये आध्यास्ते तपो बद्रिकाश्रमे धर्मो मूलं हि भगवान् सर्वो वेदमयो हरिः स्मृतान् च तद्विदां राजन् येन चात्मा प्रसीदति सत्यं दया तपो शौचं तितिक्षेक्षा समुदमः अहिंसा ब्रह्मचर्यं च त्यागः श्रद्धाय आर्जवम् संतोषः समो दृक्षेवा ग्राम्ये होपरमः शनैः नृणां विपर्जये हिक्षा मौनमात्मो विमर्शनम् अन्याद्दाद्देः संविभागो भूतेभ्यश्च यथार्हत तेषु आत्मदेवता बुद्धिः सुतरां नृषु पाण्डव श्रवणं कीर्तनं चास्म स्मरणं महतां गतिः सेवेज्यो वनतीर्दास्यं सेवेज्या वनतीर्दास्यं सक्षमात्मसमर्पणं नृणामयं परो धर्मः सर्वेषां समुदाहृतः त्रिंशत् लक्षणो वानो राजन् सर्वात्मा येन तुष्यति संस्कारा यत्राविच्छिन्नः सदीयो अजो जगादिजम् इज्जाध्यायन दानानि विहितानि द्विजो जन्मनां जन्मकर्मावदातानां क्रियाश्चाश्रमो चोदितः विप्रश्राध्यायन दीनि शरण्यशाप्रतिग्रह राज्ञो वृत्तिः प्रजागप्तु रविप्राव्या करादिभिः अभिप्राद्वा करादिभिः वैश्यस्तु वार्तावृत्तिः स्वात् नित्यं ब्रह्मकुलानुगः शूद्रश्च द्विजशुश्रुणा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्राशालीनो जाजावरो शिलाञ्छनम् विप्रवृत्तिश्चतुर्धेयं श्रेयसी चोत्तरोत्तरा
जघन्यो नो त्वमां वृत्तिम अनापदी भजेत नरः रीते राजन्यम आपत्सु सर्वेषामोपि सर्वसः रीतामृताभ्यां जीवेतो मृतेन प्रमृतेन वा सत्यामृताभ्यां ओपि वा न स्वावृत्वा कदाचन रीतम मुच्छीशलम रीतम मुंछशीलम रीतम मुंछशीलम प्रक्तम अमृतम जज्जातितम मृत्युम तु नित्यो जाचय्या स्वत् प्रमृतम कर्षणम स्मृतम सत्यानृतंच वाणिज्यम सत्यानृतंच वाणिज्यम स्ववृत्तिर्नु सत्यानृतंच वाणिज्यम सत्यानृतंच वाणिज्यम स्ववृत्तिर्निच सेवनम वर्जयित्वं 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 सदा विप्रो राजन्यश्चो जुगुप्सितं सर्वदेवमयो विप्रह सर्वदेवमयो निपः समोदमस्तपः शौचं सन्तोषकान्तिरार्जवं ज्ञानं दयाच्युतात्मतम् ज्ञानं दयाच्युतात्मत्वं सत्वञ्च ब्रह्मलक्षणं शौर्यं वीर्यं धृतिस्तेयः स्त्यागश्चात्मोजयोः क्षमा ब्रह्मण्यता प्रसादश्च सत्वञ्च खत्रलक्षणं देवो गुरुवच्युते देवगुरुवच्युते भक्तिस्त्रीवर्गो परिपोषणं आस्तिक्यम उद्यमो नित्यम नैपुण्यम वैश्यलक्षणम शूद्रस्य सन्नतिः शौचम सेवा सामिन्य अमायया अमंत्रयज्ञो हि अस्तेयम सत्यम गो विप्रलक्षणम स्त्रीनांच पति देवतानां तत् शुश्रूषानुकूलता तद्बंधुषु अनुवृत्तिश्च नित्यं तद्व्रतोधारणम् सन्मार्जनो उपोलेपाभ्यां गृहमण्डनवर्तिनै स्वयं च मुण्डिता नित्यं परिमिष्ट परिच्छदा कामैरुच्चावचै साध्वी पश्रयेण दमेन च वाक्वै सत्वै प्रियै प्रेम्णा काले काले भजत भजेत प्रतिं सन्तुष्टा अलोलुपा दक्षा धर्मज्ञा प्रियो सत्त्ववाक् अप्रमत्ता शुचिः स्निग्धा पतिं त्वपतिं भजेत जापतिं हरिभावेन भजेत जापतिं हरिभावेन भजेत श्रीदेव तत्परा हर्यात्मा हरिर्लोके पत्या श्रीदेव मोदते वृत्तिः शङ्करजातीनां वृत्तिः शङ्करजातीनां तत्तत्कुलकृतो भवेत् अचौराणाम् अपापानाम् अन्तो यान्ते भोवासी वसायिनां वृत्तिः शङ्करजातीनां तत्तत्कुलो कृता भवेत् अचौराणाम् अपापानाम् अन्तो यान्ते भोवा अन्ते वसायिनां प्रायः स्वभावविहितो नृणां धर्मो युगे युगे प्रायः स्वभावविहितो नीलं धर्मो युगे युगे वेदोद्रिग्भिः स्मृतो राजन् प्रत्यो चेहो च सर्मकृत् वृत्त्वा स्वभावकृतया वर्तमानः सकर्मकृत् हित्वा स्वभाव हित्वा स्वभावजं कर्म कर्म सनैर्गुणो तां यात् स्वभाव वृत्त्वा स्वभावकृतया वर्तमानः सकर्मकृत् हित्वा स्वभावजं कर्म सनैर निर्गुणतां यात् उपोमानं मुहुक्षेत्रं स्वयं निर्विज्यतां यात् न कल्पति पुनः सूत्रै सूत्रै उक्तं बीजं च नश्यति एवं कर्माशयं चित्त्यं कामानं कामानं अतिसेवया विरज्येतो यथा राजन् नाग्निवत् कामबिन्दुभि यस्य यद्लक्षणं प्रक्तं पुंसो वर्णाभिव्यञ्जकं तदन्नत्रापि दृश्येत तत् तत्तेनैव विनिर्दिशेत् इति श्रीमद्भागवते महाप्रभवहंससंहितायां वैयासिक्यां सप्तमस्कन्धे सदाचारनिर्णयो एकादशोऽध्यायः समाप्तः।
अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिकां सप्तम स्कंदे द्वादशोऽध्याय प्रारंभ श्री नारद उवाच ब्रह्मचारी गुरुकुले वसन्तान्तो गुरोर्हितम् आचरन् दासवद् नीचो गुरु सुदृढ़ सौहृदः सायं प्रातोरुपासीतो गुरुवाग्नि अर्को सुरोत्तमाह्नो सन्धे उभे च जातो वाको जपन् ब्रह्म सनातनम् छंद्यांसी अधीतो छंद्यांसी अधीतो गुरो राहुतश्चेत् सुयंत्रतः उपक्रमे अवसाने च चरणौ शिरसा नमेत् मेखला जीन भासांसी जटा दंडो कमुंडुलन बिब्रियाद उतो बिब्रियाद उपोबीतंच दर्भपानेर यथोदितं स्वयं प्रातः चरेत् भैक्षं गुरवे तन्निवेदयत् भुंजीतो भुंजीतो यदि अनुज्ञातो नो चेत् उपवशेत् कचित् सुशीलो मितो भुग्दक्ष सद्दधानो जितेन्द्रिय जावद् अर्थं व्यवहरे स्त्रीषु स्त्री निर्जितेषु च वर्जयेत् प्रमदागाथम् अग्र्यस्तो बृहद्व्रतः इन्द्रियाणि प्रमाथीनि हरन्ति जतिर्मनः केशो प्रसादनो उन्मर्दो उन्मर्दो स्नपनाभ्योजन अभ्यंजनादिकम् केशो प्रसादनो उन्मर्दो स्नपनाभ्योजनादिकम् गुरो गुरुस्त्रीभिर् जुवोतीभिः कारयत् नात्मनो जुवा ननु अग्नि प्रमदा नामो घृतो कुम्भो समः प्रमाणो सुतामोऽपि रह यह्याद् अन्नदा यावदर्थकृत् नोनु अग्नि प्रमदा नाम घृतो कुंभो समः प्रमाण सुरानाम ओपि अहो जह्याद् अन्नदा जावदर्थकित् कल्पयित्वात्मना जावदाभासो मीदम ईश्वरः कल्पयित्वात्मना जावदाभासो मीदम ईश्वरः द्वैतं तावत् न विरामेत ततो हि अशो विपर्ययः एतत् सर्वं गृहस्थस्य समाम्नातं यतेरुपि गुरुवृत्तिर् विकल्पेन गृहस्थस्य तस्य ऋतुर्गामिनः अञ्जनाभ्याञ्जनो उन्मर्दो स्त्री अवो लेखामीशं मधु स्रग्गन्धो लेपालङ्कारकारं त्यजेयुर्जे बृहद्वतः उषित्वैवं गुरुकुले दीजो अधीत्वावदुत् अबुद्ध च उषित्वैवं गुरुकुले दीजो अधीत्वावबुद्ध च त्रयीं साङ्गोपनिषदं यावदर्थं यथाबलम् दत्या परम अनुज्ञातो गुरुः कामं जदीश्वरः गृहं वनं वा प्रविशेत् प्रभुज्येत् तत्रो बावशेत् अग्नौ गुरौ आत्मनि च सर्वभूतेषु अधक्षजं भूतोऽयि सधामभि पश्येद् अप्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्गृहि चरन् विदितो विज्ञानः परं ब्रह्माधिगच्छति वानप्रस्थस्य वक्षामि नियमानो मुनिसन्मतानो जानास्थाय मुनिर्गच्छेत् ऋषिलोको मुहाञ्जसा न कृष्टोपच्यम् अश्नीयाद् कृष्टञ्चापि अकालतः अग्निपक्षं वथामं वा अर्को पक्षम् उताहरेत् वन्नैश्चरुपुरोड्डासानो निर्वपेत् कालो चोदितानो लब्धे नवे अन्याद्ये पुराणञ्च परित्यजेत् अग्नि अर्थोमेव शरणम् उटजं बाद्रीकन्दरं श्रयेतो हिमो वैयाग्नेर्वर्षार्को वर्षार्का तपो शाठो स्वयं अग्नि अर्थमेव
शरणम उटोजम बाद्री कंदरम श्रयेतो हिमो वैयाग्नि वर्षार कातोप आतोप साठो स्वयं केशो रोमो नखो सृष्णो मलानी जटिलो दधत कमंडलु अजीने दंडो बल्कलाग्नि परिच्छदान चरित बने द्वादशाब्दान अष्टौ वा चतुरो मुनिः दौ दौ एकं वा यथा बुद्धिर्न विपद्येत कृच्छतः जदा कल्पः क्रियायां व्याधिभिर्जरयाथो वा अन्विक्षिक्यां व्याविद्वायं कुर्याद्दनसोनादिकं कुर्याद् अनशोद अनशो अनशदानिदिकम् आत्मनि अग्निन आत्मनि अग्निन समारपो संन्यस्ता अहम् आत्मोतम् करणेषु नश्यत् सम्यक् संघ्यातं तु यथा अर्हत खे खानि वायु निःशासंस्ति यः सि उष्मणामात्मवान् अपशस्रिक् श्लेष्मो पूषा पूषानि खितौ शेषं यथोद्भवम् वाचम् अग्नौ सवक्तव्याम् इन्द्रे शिल्पं करौ अपि पदानि गत्वा वयसि रत्तोपस्थं प्रजापतौ मृत्योपायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षु सोत्रं सनादेन स्पर्शेनाध्यात्मनि त्वचं रूपाणि चक्षुषा राजन् ज्योतिषी अभिनिवेशयत् अप्सु प्रचेतसा जुहां जुहांग्रेर वैघ्राणं खितौ नशेत् रूपाणि चक्षुषा राजन् ज्योतिषी अभिनिवेशयत् अप्सु प्रचेतसौ जिह्वाघ्रेयैर्घ्राणं खितौ नशेत् मनोरथैश्चन्द्रे बुद्धिं बोद्धै कवौ परे कर्माण्यध्यात्मना रुद्रे जदहं ममता क्रिया सत्येन चित्रं क्षेत्रज्ञे गुणैर्वैकारिकं परे अप्सु खितिम् अपोज्योतिष्वादो वायो नवस्वम् अमु नवसि अमु कुटस्थे त्वत् च महति तदव्यक्ति अक्षरे च तत् अप्सु खितिम् अपोज्योतिष्वाद् ज्योतिषी अदो वायो नवसि अमुं कुटस्थे त्वच्च महति तदव्याप्ति अक्षरे च तत् इति अक्षरो तयात्मनं चिन्मात्रम् अवशेषितं ज्ञात्वादयोरथो विरमेत दग्धयो निरिवानलः इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकं सप्तमस्कन्धे युधिष्ठिर नारद संवादे आश्रमधर्मो द्वादशो अध्यायः समाप्तः अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकं सप्तमस्कन्धे त्रयोदशोऽध्यायः प्रारम्भः श्रीनारद उवाच कल्पस्तु एवं परिव्रज्यो देहामात्रावशेषितः ग्रामैकरात्रो वीधिना निरपेक्षश्चरेद्महिं बिभ्रियाद् यद्दशो वासः कौपीनाच्छादनं परं त्यक्तं न लिङ्गाद् दण्डादिरन्यत् किञ्चिद् अनापदि एक एव चरेत् भिक्षोरात्मा रामो अनुपाश्रयो सर्वभूतो श्रीशान्तो नारायणो परायणः पश्येदात्मनि अदो विश्वं परे सदशतो अव्ययी आत्मानञ्च परं ब्रह्म सर्वत्र सदसद्मयी सुप्तो प्रबोधयोः सन्ध्यावात्मनो गतिमात्मदिक् पश्यन् बन्धञ्च मोक्षञ्च
माया मात्रम न वस्तुतः नाभि नंदे ध्रुवम मृत्युम अध्रुवम वासो जीवितम कालम परम प्रतीक्षेत भूतानां प्रभवाप्ययम् नाशास्त्रेषु सज्जेत नोपो जीवेतो जीविकां बादो बादांस्तजेत त्वर्कानुपक्षं कञ्चन संश्रयेत् न शिष्यानुबन्धित ग्रंथान नैवाभाषेत बहून न व्यक्षाम उपोजुंजित नारंभ्यान आरभेत कचित न शिष्यानुबंधी बदनी बंधीन ग्रंथान नैवाभाषेत बहून न शिष्यानुबदनीतो न शिष्यानुबदनीतो ग्रंथानुनैवाभ्यसेत् बहून न व्यक्षाम उपजुञ्जितो नारम्भ्यानारभेत् कचित् सयतेराश्रमः प्रायो धर्म हेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रियाद् ऊतो वा त्यजेत् अव्याक्त लिंगो व्याक्तार्थो मनीषी उन्मत्त बालवत् कबीर मूको बदात्मनम् सदृष्टा दर्शयेत् नृणाम् अत्रापि उदाहरन्तिमितिहासं पुरातनं प्रह्लादस्य च संवादं मुनेराजोगरस्य च त्वं तं शयानम् अधूपस्ति कलि त्वं शयानम् अधोपस्ते कबीर्यां शज्जसानुनि रजोस्थलैस्तनुदेशैर्निगूढाम् अमलतेजसां ददर्श लोकानो विचरन् लोकतत्त्वो विदित्स्वया ब्रीतो अमात्वै कतिपयैर्प्रह्लादो भगवत्प्रियः कर्मण्याकृतिभिर्वाचो लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनाजं वै सो असौ इति न वेति च त्वं नत्वाभ्यर्चो विधिवत्पादयो शिरसा स्पृशन् विदित्सूरिदम् अप्राक्षित् महाभागवत असुर बिभर्षि कायं पिबानं सोद्यमो भोगवान् यथा वृत्तञ्चेहो उद्यमोवतां भोगो वित्तो बतामिहु भोगिनां खुलो देहो वयं पिबा भवति नान्यथा न ते शयान अस्यो निरुद्यमस्यो ब्रह्मन्नो हि अर्थो यतो एव भोगः अभोगिन अयं तव विप्रो देहो पिबा यतोस्तद् वद् न तद्वद् न खमञ्चेत् कोभिः कल्पो निपुनदृक् चित्रो प्रियो कतः सम लोकस्य कुर्वतः कर्म शेषे तद् वीक्षिता पिबा सिनाद्वाच स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तं तम् अभ्याहो तद्वागमृतजन्त्रितः श्री ब्रह्मन् उवाच वेदेदम् असुरो श्रेष्ठो भवानो नोनु आर्जो सन्मतः इहोपो रमयोर्नीनां पदानि आध्यात्मचक्षुषा जस्यो नारायणो देवो भगवान् हृद्गतो सदा भक्त्या केवलया ज्ञानं धुनोति ध्वान्तमर्कवत् तथापि ब्रूमहि प्रश्नांस्तवो राजन् यथा श्रुतं सम्भाषणीय हि भवानात्मनः शुद्धिमिच्छता तृष्णया भवोवाहिन्या योगै कामैरपूर्यया कर्माणि कार्यो मानो अहं नानाजनेषु योजितः यदृच्छया लोकमिमं प्रापीतः कर्मभिर्भ्रमन्
सर्गाप वर्गोय सर्वा सर्गाप वर्गयोर द्वारम तिरस तिरश्चान पुनरस च तत्रापि दंपतिनांच सुखायान्यापनुत्वये कर्माणि कुर्वतां दृष्ट्वा निवृतो अस्मि विपर्ययम् सुखम अश्वात्मनो रूपम सर्वे होपोरतिस्तनु मनः संस्पर्शजानो दृष्ट्वा भोगानो स्व स्वापि संविषाणो इति एतद् आत्मनि स्वार्थं संत्यं विस्मृतो वै पुमान विचित्राम् असति द्वैते घोराम् आपनोति संस्थितिं जलं जदुद्भवैश्चन्यं जलं जदुद्भवैश्चन्यं हित्वाज्ञो जलकां मया मृगो तृष्णाम् उपाधावेत् तथा नत्रार्थो दृक्षतः देहादिभिर्दैवो तन्त्रैरात्मनः सुखमिहत दुःखयात्तायं चानीशस्य क्रिया अमोघा कृतः कृतः आध्यात्मिकादिभिर्दुःखैरविमुक्तस्य कर्हिचित् मर्त्यस्य कृच्छोपनतैरर्थैः कामै क्रियते किं पश्यामि धनिनां क्लेशं लुब्धानाम् अजितात्मनां भयाद् अलब्धनिद्राणां सर्वतो अभिविशङ्कित विशङ्किनां राजो राजो राजोतश्चौरतः राजोतश्चौरतः शत्रो सज्जनाद् पशुपक्षीतः अभ्यर्थ अर्थिभ्यो अर्थिभ्यो कालतो श्वास स्वास्मान् नित्यं प्राणार्थो बद्भयम् राजतश्चौरतः शत्रुः सज्जनात् पशुपक्षितः अर्थिभ्यो कालतः स्वास्मान् नित्यं प्राणार्थो बद्भयम् शोको मोहो भयो क्रोधो रागो क्लव्य क्लव्य समाश्रमादयः जन्मूलः शूर्ष जन्मूलः शूर्णेणं जहि जह्यात् स्पृहं प्राणार्थयोर्बुधः मधुकारं महासर्पौ मधुकारं महासर्पौ लोके अस्मिन् गुरुत्तमौ वैराग्यं परितोषञ्च प्राप्ता यद्दीक्षया वयं यच्छिक्षया यच्छिक्षया वयं वैराग्यं परितोषञ्च प्राप्ता यच्छिक्षया वयं विरागः सर्वकामेभ्यो शिक्षितो मे मधुव्रतात् कृच्छाप्तं मधुवद्वित्वं हित्वापि अन्नहरेत्पतिम् अनिहो परितुष्टात्मा यदृच्छो उपोन्नतादहं नो चेच्छये बहुवाहानि बहुवाहानि महाहि महाहीरिवो सत्त्वान् क्वचिद् अल्पं क्वचिद् भूरि भुङ्क्ते अन्यं यत् यद् वा साधु यत् यत् साधु वा साधु वा क्वचिद् भूरि गुणोपेतं गुणहीनम् उत क्वचित् श्रद्धयो उपहृतं कापि कदाचित् मानवर्जितं भुञ्जे भुङ्क्ताथो कस्मिंश्चित् दीवानक्तं यदृच्छया खौमं दुकुलम् अजीर्णं चिरं बल्कलमेव वा वशे अन्नदपि सम्प्राप्तं दृष्टो भोगतुष्टधीरहं क्वचिच्छये धरोपस्ते तृणपर्णास्मो भस्मसु कदाचित् प्रासादपर्याङ्के कशिपौ वा परेच्छया कश्चित् स्नातु अनुलिप्ताङ्गः सुवासः स्रक् व्यालङ्कृतः रथे भाष्यैश्चरे कापि दिग्वासा गृहो वद्विभो नाहं निन्दे न च स्तौमि स्वभावविषमं जनम् एतेषां श्रेयो आशासे ऊतैकात्मं महात्मनि विकल्पं जुहुयात् चित्तौ त्वां विकल्पं जुहुवात् चित्तौ विकल्पं जुहुवात् चित्तौ त्वां
मनस्वार्थो विभ्रमे मनोवैकारिके हुता तम माययाम जुहोति अनु आत्मानुभूतो तम मायाम जुहुयात सत्यो दृग्मुनिः ततो निरीहो विरमित सानुभूत्वात्मनि स्थितः स्वात्मो वृत्तम् मयेत्थम् ते सुगुप्तमोऽपि वर्णितम् व्यापेत्वं लोको शास्त्र शास्त्राभ्यां भवान् हि भगवत्परः श्री नारदवाचो धर्मं पारमहंसं वै मुनिः श्रुत्या असुरेश्वरः पूजयित्वा ततः प्रीत्व आमन्त्रो प्रजजो गृहम् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैया शिक्षां सप्तम स्कन्दे युधिष्ठिर नारद संवादे ज्योतिधर्मस्त्रयोदशोऽध्याय समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैया शिक्षां सप्तम स्कन्दे चतुर्दशोऽध्याय प्रारम्भः। श्री युधिष्ठिर उवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा जयाद्देवरीशे ब्रूहि मादृश गृहमूढधि। श्री नारद उवाच गृहेषु अवस्थितो राजन् क्रियाः कुर्वं यथोचितः वासुदेवार्पणं साक्षाद् उदा दुपाशीतो महामुनेन श्रृण्वन् भगवतो अभिघ्नम् अवतारो कथामृतम् श्रद्दधानो यथा कालम् उपोषान्तो जनावृतः सत्सङ्गात् शनकैशङ्ग्यम् आत्मजायात्मजादिषु विमुञ्चेत् मुच्यमानेषु स्वयं स्वप्नवत् उत्थितः सत्सङ्गात् शनकै संयम आत्मजायात्मजादिषु विमुञ्चेत् मुच्यमानेषु स्वयं स्वप्नवद् उत्थितः यावदर्थो मुपासीन देहे गेहे च पण्डितः विरक्तो रक्तवद् अत्रो निलोके मरतां नश्यत् नश्यत् ज्ञातयोः पितरो पुत्रा भ्रातरोः सुहृदापरे यद्वद् अन्ति यदिच्छन्ति चानुमोदेतो निर्ममः दिव्यं भौमं चान्तरिक्षं वित्तम् अच्युत निर्मितं तत्सर्वम् उपोजुञ्जान एतत् कुर्यात् सतो बुधः यावत् भ्रियते जठरं तावत् सत्त्वं हि देहिनाम् अधिकं जो अभिमन्येत सस्तेन दण्डमर्हति मृगोऽष्टोक्खरो मर्काक्षुसरीसृपो खगो मक्षिकः आत्मनः पुत्रवत् पश्येत् त्वयिरेषाम् अन्तरं कियत् त्रिवर्गं नातिकृच्छेन भजेत् गृहमेद्यपि गृहमेदि अपि यथा देशं यथा कालं यावद्दैवोपोपादितम् आशाघ्यान्ते अवोषायिभ्यो कामानो संविभजेत् यथा उपि उपेकामात्मनो उपि एकात्मनो दारानं नृणां सत्तो गृहो अयत यतः जह्याद् यदर्थे स्वान् प्राणान् हन्याद् वा पितरं गुरुं तस्यां स्वत्वं स्वत्वं स्त्रियां जह्याद् यस्ते नज्यो जितो जीतः तस्यां स्वत्वं स्त्रियां जह्याद् जस्ते नह्य जितो जीतः कृमिबीडो भस्मो निष्ठान्तं केदं तुच्छं कलेवरं कौतदीयो रतिभार्या कायम् आत्मा नवच्छदि सिद्धैर्यज्ञावशिष्टार्थै कल्पयेद् वृत्तिमात्मनः शेषेस्त्वात्मं त्याज्यन् प्राज्ञो पदवीं महतामियात्
देवान् ऋषीणो निभूतानि पितृनात्मनम् अहन्यहम् स्वृत्वा स्वित्वा गतिवित्तेन जजेत पुरुषं पृथक् जर्ह्यात्मनो अधिकाराद्यः सर्वः सूर्यज्ञो सम्पदः वैतानिकेन विधिना अग्निहोत्रादीना जजेत् न हि अग्निमुखतो अयं वै भगवान् सर्वयज्ञभुक् इज्जेत हविषा राजन् यथा विप्रमुखे हुतोई तस्माद् ब्राह्मणो देवीषु मर्तादिषु जतार्हत त्वयि कामैर् जजस्वैनं क्षेत्रज्ञं ब्राह्मणाननु कुर्याद् अपर पक्षीयं माशि प्रोष्ठो पदे द्विजः श्राद्ध्यं पित्योर् श्राद्धं पित्योर् यथा वित्त्वं यद्बन्धुनाञ्च वृत्तवान् अयने विशुवे कुर्याद् व्यतिपाते दिनक्षये चन्द्रादित्योपरागे च द्वादश्यां श्रवणेषु च तृतीयां शुक्लपक्षे नवम्याम् अथ कार्तिके चतुःसहस्रीष्वपि अष्टकासु चतुःसहस्रीष्वपि अष्टकासु हेमन्ते शिशिरेस्तथा माघे च शितो सप्तम्यां मघाराका समागमे राकाया चानुमत्वा च मासोर्खानि युतानि ओपि द्वादश्याम् अनुराधा शात्श्रवणस्त्रीशो उत्तरः द्वादश्याम् अनुराधा श्वात्श्रवणस्त्रीशो उत्तरः त्रिशिष्वेकादशी वासु जन्मार्को श्रोणो योगो जुक त एते श्रेयसो काला नृणां श्रेयो विवर्धना कुर्यात् सर्वात्मनैतेषु श्रेयो अमोघं तदायुषः एषु स्नानं जपो होमो व्रतं देवद्विजार्चनं पितृदेवनिभूतेभ्यो यद्दत्तं यद्ध्यानस्वरम् एषु स्नानं जपो होमो व्रतं देवद्विजार्चनं पितृदेवनिभूतेभ्यो यद्दत्तं तद्ध्यानस्वरम् संस्कारकालो जायया अपत्यस्वात्मनस्तथा प्रेतो संस्था मृताश्च कर्मण्यभ्युदये संस्कारकालो जायया अपत्यस्वात्मनस्तथा प्रेतो संस्था मृताश्च कर्माणि अभ्युदये नृप अथो देशानो प्रवक्षामि धर्मादिश्रेयो अह आवहान स वै पुण्यतमो देशः सत्पात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेतच्चराचरं यत्रोह ब्रह्मनुकूलं तपो विद्वादयान्वितम् यत्रो हरिर्हर्षा स देशः श्रेयसां पदं यत्रो गङ्गादयो नद्यः पुराणेषु च विश्रुतः सरांसी पुष्करादीनि क्षेत्राणि अर्हाश्रितानि उतो कुरुक्षेत्रं गयोशिरः प्रयागः पुलहाश्रमः नैमिषं फाल्गुनं सेतुः प्रभासो अथ कुशस्थलिः वाराणसी मधुपुरी पम्पाबिन्दुसरस्तथा नारायणाश्रमो नन्द्या सीतारामाश्रमादयो सर्वे कुलाचला राजन् महेन्द्रो मलयादयो एते पुण्यतमा देशहरेरर्जाश्रिताश्च ये एतान् दिशान् निषेवेतो श्रेयस्कामो हि अभिघ्नः सः
धर्मो हि अत्रेहितम् धर्मो हि अत्रेहितम् पुंसाम सहस्राधिफलोदय पात्रम तत्रो निरुक्तम वैकविभिः पात्रवित्तमयि हरिरेवैको उर्विश जन्मयम् वै चराचरम् देव देवर्षि अर्हत्सु वै सत्सु तत्रो ब्रह्मात्मजादिषु राजन् जदग्रो पूजायम् अतो पात्रोत्तयाच्युतः जीवो राशिभिराकीर्ण अण्डकोशाङ्ग्रीपो महान् तन्मूलत्वाच्युतेज्या तन्मूलत्वादच्युतेज्या सर्वजीवात्मोतर्पणम् पुराणि अनेन सृष्टानि नेतिर्यग् ऋषिदेवतः शेते जीवेन रूपेण परेषु पुरुषो हि असौ तेषु एव भगवान् राजं स्तारयत्तारतम्येन वर्तते तेषु एव भगवान् राजं स्तारतम्येन वर्तते तस्मात् पत्रं हि पुरुषो जावानात्मा जथे जथे जथेयते दृष्ट्वा तेषां मिथो नृणाम् अवज्ञानात्मतां नृप त्रेतादिषु हरेरर्षा क्रियायै कविभिः कृता ततोऽर्चयाम हरिं केचित् संश्रद्धया श्रद्धायो सपर्यया उपासतो उपास्तापि नार्थदा पुरुषोद्दिशाम् पुरुषेषु अपि राजेन्द्रो सुपात्रं ब्राह्मणं विदुः तपसा विद्वया तुष्टा धत्ते वेदं हरेस्तनुं नोनु अशो ब्रह्मणा राजन् कृष्णस्य जगदात्मनः पुनन्तः पादरजसा स्त्रीलोकिं दैवतं महत् इति श्रीमद्भागवतजी महाप्राणे परमहंससंहितायां वैयासिक्षां सप्तमस्कन्धे सदाचार निर्णय चतुर्दशोऽध्यायः समाप्तः। अथो श्रीमद्भागवतजी महाप्राणे परमहंससंहितायां वैयासिक्षां सप्तमस्कन्धे पञ्चदशोऽध्याय प्रारम्भः। श्री नारद उवाच कर्मनिष्ठा द्विजहा केचित् तपोनिष्ठा निपापरे श्राद्धाये अन्ये प्रवचने केचन ज्ञानो योगयोः ज्ञानोनिष्ठायो देयानि काव्यान्यान् अन्तमिच्छता ज्ञानोनिष्ठाय देयानि काव्यानि अनन्तामिच्छता दैवे च तद् अभावे साद् इतरेभ्यो यथार्हतः द्वौ दैवे पितृकार्ये त्रीने कैकम् उभयत्र वा भोजयेत् सुसमृद्धोऽपि साध्ये कुर्यात् न विस्तरम् देशो कालोचितो श्रद्धया द्रव्योपात्यार्हनानि च सम्यग् भवन्ति नैतानि विस्तरात् सजनार्पणात् देशे काले च संप्राप्ते मुनि अन्यं हरिदैवतं श्रद्धया विधिवत् प्राप्ते नस्तं कामधुक्षयम् देवर्षि पितृभूतेभ्यो आत्मने सज्जनाय च अन्यं संविभजन् पश्येत् सर्वं तत् पुरुषात्मकं न दद्यादमीशं साध्ये न चाध्याद्धर्मो तत्त्ववित् न दद्याद् आमिषं साध्ये न चाद्याद्धर्मो तत्त्ववित् मुनि अन्नै सात्परा प्रीतिर्यथा न पशुहिंसया नैतादृशः परो धर्मो नृणां सद्धर्ममिच्छताम् न्यासो दण्डस्य भूतेषु मनोवाक्कायोजस्य एके कर्म मयानो यज्ञानो ज्ञानिनो यज्ञवित्तमः आत्मसंयमने अनिहा जोति ज्ञानो दीपीते द्रव्यो यज्ञैर्यक्षमानं दृष्ट्वा भूतानि बिभ्यति
एशो मा कोरुनो अन्याद अतजज्ञो हि अशुपीतो ध्रुवम् तस्मा दैवोपपन्नेन मुनि अन्येनापि धर्मवित् संतुष्टो अहरह कुर्यात् नित्यो नैमित्तिकी क्रियाः विधर्मः परधर्मश्चो अभासो उपमाच्छलः अधर्म शाखा पंचेमा धर्मज्ञो अधर्म वक्तजित् धर्मो बाधो विधर्म स्वात् परधर्मो अन्न चोदितः उपधर्मस्तु पाषंडो दम्भो वा शब्दो भिच्छलः जस्तु इच्छया कृतः पुंभीर राभासोहि आश्रमात् पृथक् स्वभावो विहितो धर्मः कस्यो नेष्टो प्रशान्तै धर्मार्थम् ओपि नेहेत जात्रार्थं वा अधनो धनम् अनिहानिहमानस्यो महाहेरिव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मो रामस्य यत्सुखं कुतस्तत्कामलोभेन धावतो अर्थे हयादिशः सदा संतुष्ट मनसः सर्वा शिवमयादिशः शर्करा कंटकादिभ्यो जथोपादनं पदः शिवं संतुष्टः केनो वा राजन्न वर्ते त्वापि वारिना औपस्थो जिह्वकार्पणाद् औपस्थो जिह्वकार्पणाद् गृहोपालायते यनः असंतुष्टस्य विप्रस्य तेजो विद्या तपोयसः श्रवन्ति इन्द्रिय लौलेन ज्ञानं चैवावकीर्यते कामो स्वान्तं हि खुत्तिरभ्यां क्रोधस्वैतत्फलोदयात् जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः पण्डिता बहवो राजन् बहुज्ञा संशयस्थितः सदसंपतयोरोपि एके असंतोषात् पतति अध संकल्पाद् असंकल्पाद् जयेत् कामं क्रोधं काम विवर्जनात् अर्थान् अर्थे क्षया लोभं भयं तत्यावमर्शनात् अन्विक्षिक्या शोको मोहौ दम्भं महदुपाससे जोगान्तरायानो मौनेन हिंसां कामादि अनिहया कृपया भूतजं दुःखं दैवं जज्ञात् समाधिना आत्मजं जोगविर्जेन निद्रां सत्तो निषेवया रजः स्तमश्च सत्येन सत्त्वञ्च उपशमेन च एतत् सर्वं गुरु भक्ता पुरुषो हि अञ्जसा जयेत् जस्यो साक्षात् भगवति ज्ञानदीपप्रदे गुरु मर्तश्वाद्धि सुतं दश सर्वं कुञ्जरसौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः जोगेश्वरैर्विमिग्राङ्घ्रिर्लोको जं मन्नते नरं सर्वर्गो संयमयिकान्तः सर्वा नियमचोदनः तदन्ता ज्योदीन योगा नावहेयु समावः यथा वार्तादयो हि अर्था योगस्वार्थो न बिभ्यति अनर्थायो भवेयुः स्म पूर्तोमिष्टं तथा सहतः यश्चित्तो विजये जत्तो सत् निस्सङ्गो अपरिग्रहो एको विविक्तो शरणो भिक्षुभैर्भक्षोमितासनः भिक्षुभैर्भिक्षुभैक्षामितासन भिक्षुर्भक्षामितासन देशे शुचौ समे राजन् संस्थाप्यासनम् आत्मनः स्थिरं सुखं समं तस्मिन् आसीत् अश्चित्तर्यङ्गो ओमिति प्राणौ सं निरुद्धात् पूरकुम्भको रेचकै तावद् मनोस्त्याजेत् कामान् स्वनाशाग्रो निरीक्षणः यतो निस्वरति मनः कामो हतं भ्रमत् ततःस्ततो उपाहृतो हृदि रुन्धाद् क्षणैर्बुध
एवं अभ्यस्यति अतश्चित्तम् एवं अभ्यस्यति अतश्चित्तम् कालेन अल्पीयसा यतिः अनीशं तस्य निर्वाणं याति अनिर्बन्धनो बह्निवत् कामादिभिरनाविध्वं कामादिभिरनाविध्वं प्रशान्तात्मा क्षीरवृत्त यत् चित्यं ब्रह्म सुखस्पृष्टं नैवोत्तिष्ठेत कर्हिचित् कामादिभिरनाविध्वं प्रशान्ताखिलवृत्ति यत् चित्यं सुखो चित्यं ब्रह्म सुखस्पृष्टं नैवोत्तिष्ठेत कर्हिचित् यः प्रवज्यो गृहात् पूर्वं त्रिवर्गावोपनात् पुनः यदि सेवतो तान् भिक्षु स वै बन्तासि अपत्रपः ज्वै स देहोश्रितो अन्यात्मानं मर्तो वीटकृमिभस्मवत् त एनम् आत्मस्वात् कृत्वा श्लाघयन्ति हि असत्तमः गृहस्थस्य क्रियात्यागो व्रतत्यागो बटोरपि तपस्वीनो ग्रामसेवा भिक्षोरिन्द्रियो लोलता आश्रमापसदा हि एते खलु आश्रमविरम्भनः देवमाया विमूढांस्तानुपेक्षेतानुकम्पया देवमाया विमूढांस्तानुपेक्षेतानुकम्पया आत्मानञ्चेद्यानियात् परं ज्ञानोधुताशयोः किमिच्छन् कस्यो वा हेतोर्देहं पुष्णातिलम्पट आहू शरीरम् अथमिन्द्रियाणि हयानभीषून मनो इन्द्रियेशं बत्मानि मात्राधिशनञ्च सूत्रं सत्यं बृहद्बन्धु रमीशसृष्टम् अक्षं दशो प्राणो मधर्मधर्मौ अक्षं दशप्राणम् अधर्मधर्मौ चक्रे अभिमानं रथिनञ्च जीवं धनुर्हि तस्य प्रणवं पठन्ति स्वरन्तु जीवं परमेव लक्ष्यम् रागो देशस्य लोभस्य शोकमहो भयं मदः मानो अवमानो असूया च माया हिंसा च मत्सरः रजः प्रमादः खुन्निद्रा शत्रोऽवस्त्येव मादयो रजस्तमो प्रकृतयो सत्त्व प्रकृतयो क्वचित् जावन्निकायम् अथामात्मवशोपकल्पम् जावत् निकायो मथो मात्मो वशो उपकल्पम् जावत् निकायो रथो मात्मो वशो उपकल्पम् धत्वे गरिष्ठो चरणार्चनया निशातम् नो चेत् प्रमत्तमसद् इन्द्रियो बाजीषुता नित्योत्पथम् विषयो दस्युषु निक्षिपन्ति ते दस्यवः सहयसूतममं तमो अन्धे संसारकूपो उरु मृत्युभये क्षिपन्ति प्रवृत्तञ्च निवृत्तञ्च द्विविधं कर्म वैदिकम् आवर्तते प्रवर्तते निवर्तेन अश्नुते अमृतं हिंसं द्रव्यमयम् काम्यम् अग्निहोत्रादि अशान्तिदं दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुः सुतः एतादिष्टं प्रवृत्त्वाख्यं हूतं प्रहूतमेव च पूतं सुरालयारां मकूपाजिव्यादिलक्षणं द्रव्यो सूक्ष्मो विपाकश्च
धूमो रात्रिरपक्षयो अयनम दक्षिणम सोमो दर्शो औषधि विरुदा अन्यम रेतो इति क्नेश अन्यम रेतो इति क्नेश पितृयानम पुनर्भव एकैकस्येनानु पूर्वा भूत्वा भूते हो जायते निषेकादि शमशानान्त्वयि संस्कारे संस्कृतो द्विजः इन्द्रियेषु क्रियायज्ञानो ज्ञानो दीपेषु जुहवति इन्द्रियाणि मनसि ऊर्मौ इन्द्रियाणि मनसि ऊर्मौ वाचि वैकारिकं मनः वाचं वर्णो समाम्नाये तमो ओङ्कारे स्वरे नशेत् ओङ्कारं बिन्दौ नादे त्वं तन्तु प्राणे महति अमुम् अग्निः सूर्यो दिवा प्राण्यः शुक्लो वा शुक्लो राकुत्वरं सराट् अग्निः सूर्यो दिवा प्राण्यः शुक्लो राकुत्वरं सराट् विश्वो रथो तैयसः प्राज्ञस्तुर्यो आत्मा समन्वयात् देवजानमिदं प्राहुर्भूत्या भूत्वानुपूर्वणः आत्मो जाजी उपशान्त्वात्मा हि आत्मस्थो न निवर्तते य एते पितृजानेनाम् मयने य एते पितृदेवानाम् अयने वेदो निर्मिते शास्त्रेण चक्षुषा वेदो जनस्तोऽपि न मुह्यति आदौ अन्ते जनानां सद् विहरन्तः परावरं ज्ञानं गेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयं अबाधितोऽपि हि अभासो यथा वस्तुतया स्मृतः दुर्घटत्वाद् दैवीन्द्रिय दुर्भगटत्वाद् ऐन्द्रियकं तद्वद् अर्थो विकल्पितं खित्वादीनां इहार्थानां छाया न कतोमापि हि न संघातो विकारोऽपि न पृथग् नान्यतो मृषा धातवो अवयवित्वाच्च धातवो अवयवित्वाच्च आत्मात्रावयवैर्विना धातवो अवयवित्वाच्च तन्मात्रावयवैर्विना धातवो अवयवित्वाच्च तन्मात्रावयवैर्विना न न सु अर्हति असत्ति असत्योवय विन्नाशन् अवयवो अन्ततः धातवो अवयवित्वाच्च तन्मात्रावयवैर्विना न सु हि अर्हसि असत्योवयो विन्नाशन् अवयोबो अन्ततः स्वात् सदृशो स्वात् सदृशो भ्रमतस्तावद् विकल्पे सति वस्तुनः जाग्रत् स्वप्नौ यथा स्वप्ने तथा विधि निषेधता भावाद्वयं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनो वर्तयन् सानुभूतेह त्रीन स्वप्नानो धुनुते मुनिः कार्यो कारणो वस्तैको दर्शनं पटो तन्त्रुवत् अवस्तुत्वात् विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्मणि परे साक्षात् सर्वकर्म समर्पयं मनोवागतनुभि पार्थो क्रियाद्वैतं तदुच्यते आत्मो जाया सुतादीनाम् अन्येषां सर्वदेहिनां यत्स्वार्थ कामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद्यस्सो वाणीषिध्वं स्वाद्येन यत्रो यतो नृपो स जेने हेतो कार्याणि नरो मन्वैरनापदि एतैरन्वेष्य वेदोक्तैर्वर्तमानः सकर्मभिः गृहेऽपि अस्य गतिं जयाद्
राजंस्तद्भक्ति भांग नरः एतैरन्यस्य वेदत्वैर्वर्तमानः सकर्मभिः गृहे ओपि अस्य गतिं जयात् राजंस्तद्भक्ति भांग नरः यथा हि जूयं निपदेव दुस्तज्याद आपोदोगनाद उत्तरोत्वात्मन प्रभु जता हि जूयं निदेव निपदेव जता हि जूयं निपदेव दुस्तज्याद अपदोगनाद उत्तरतात्मन प्रभु यत्पादो पंकेरुहो सेवया भवानार्षित् निर्जितो दिग्गजः क्रतून अहम् पुरा भवम् कश्चित् गंधर्वो उपबर्हण नाम्नातीत महाकल्पे गंधर्वानम् सुसन्वतः रूपो पिशलो माधुर्यो शोर्गंधो प्रियदर्शनो स्त्रीणाम् प्रियतमो नित्यम् मत्तो स्वापुरलम् पटो एकदा देवो सत्वेतु गंधर्वाप्सरसाम गणः उपहुता विश्वश्रीग्भीर हरि गाथो उपगायने अहंच गायंस्तद् विद्वानो स्त्रीभिः परिवितो गतः ज्ञात्वा विश्वश्री स्तन्मे हेलनम से पुरोजसा जाहि त्वं शुद्रम शुद्रताम आशु नष्ट श्री कित हेलनः तावत् दास्यामहं यज्ञे तत्रापि ब्रह्मवादिनं शुश्रूषयानुसंगेन प्राप्तो अहम् ब्रह्मपुत्रताम् धर्मस्ते गृहमेधयो वर्णितो पापनाशनः गृहस्थो येन पदवीम् अञ्जसा न्यासीनां यत् जुयं निलोके बत भूरिभागा लोकं पुनानामुनयो ओ विजन्ति येषां गृहानावसीति अवसतीति साक्षात् गुरं परं ब्रह्म मनुष्यलिङ्गं सवा अयं ब्रह्म महद्ब्रह्मिज्ञो कैवल्य निर्वाण सुखानुभूतिः सवा अयं ब्रह्म महद्ब्रह्मिज्ञो कैवल्य निर्वाण सुखानुभूतिः प्रियः सुहृद् वा खलु मातुलेय आत्मार्हणीय विदिकेत् गुरुश्च मौनेन भक्तोपशमेन पूयः प्रसीदतामेशो सत्वतां पतिः शिशुकुवाच इति देवर्षिण प्रक्तं निशम्यो वरतर्षभो पूजयमासो सुप्रीतः कृष्णं च प्रेम विह्वल कृष्णो पार्थौ उपामन्त्रो कृष्णो पार्थौ उपामन्त्रो पूजितः प्रजजो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थो परम विस्मितः इति दाक्षायणीनां ते पृथग् वंशाः प्रकृतिता देवासुरमनुस्वाद्वा लोकायत्रोचराचरः इति श्रीमद्भागवतं महापुराणे परमहंसायां संहितायां वैया शिक्षां सप्तमस्कन्धे युधिष्ठिर नारद संवादो पञ्चदशोऽध्यायः समाप्तः इति अनेन सहो सप्तम स्कन्धो समाप्तयां गतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाद् भवेत् असतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो राविर्मा एधि वाञ्छकल्पतरुस्य कृपा सिन्धुभ्यो पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।